भक्तांबर स्तोत्र को आदिनाथ स्तोत्र भी कहा जाता है। इसमें भगवान आदिनाथ का गुणगान किया गया है। इसकी रचना 108 मुनि आचार्य श्री मानतुंगाचार्य जी ने की है। जब राजा ने मानतुंगाचार्य के उत्कर्ष से द्वेषभाव रखते हुए उनको बंदी करा दिया और 48 कमरों के पीछे हर एक कमरे को ताला लगाकर उनको बंदी बनाया गया। उन्होंने अपनी प्रतिभा तथा तपस्या से ज्ञान से भक्तांबर स्तोत्र में भगवान आदिनाथ का गुणगान करना शुरू किया। उनके एक एक स्तोत्र के रचते हुए एक एक ताला टूट गया। श्री आचार्य जी 48 तालों के बंदीगृह से अपने आप बाहर आए। यह सुनकर राजा बहुत प्रभावित हुआ। उन्होंने आचार्य जी से क्षमा मांगी और स्वयं जैन धर्म का स्वीकार किया। इस स्तोत्र में दिए गए हर एक स्तोत्र का अपनी अपनी विशेषता है। मानव कल्याण के लिए आचार्य जी ने दिया गया यह एक उपहार है। आओ, भगवान आदिनाथ का गुणगान श्रद्धापूर्वक करके मनुष्य जन्म का कल्याण होने हेतु प्रार्थना करें। श्री आदिनाथाय नमः। ॐ नमो अरिहन्तानं, ॐ नमो सिद्धानं, ॐ नमो आयर्यानं, ॐ नमो वज्झायानं, नमो लोये सव्वसाहुनं। एसो पञ्चनमोकारो सव्वपावपनाशनम्, मङ्गलानां च सर्वेसिं पडमं हवै मङ्गलम्। अथ श्रीभक्ताम्बरस्तोत्रम्। भक्ताम्बरप्रणतमौलिमणिप्रभानां मुद्योदकं दलितपापतमोवितानं सम्यक् प्रणमजिनपादं योगं युगादा वालम्बनं भवजले पतता जनानां यः संसृतसकलवाङ्मयतत्त्वबोधा दुभुत्वबुद्धिप्रटुभूसुरलोकनाथे स्तोत्रे जगत्रे चित्तहरेरुदारे तोषे किलाहमतिमपतिं प्रथमं जिनेन्द्रम्। बुद्ध्या विनापि विबुधार्चितपादपीठ स्तोतु समुगतमतिर्विगत्रपोऽहम् बालं विहाय जलसंस्थितमिन्दबिम्बं मनकम् इच्छिति जनसहसा गृहीस्थम्। वक्तु गुणान् गुणसमुद्रशशाङ्ककान्ताना कस्ते क्षमः सुरगुरु प्रथमोऽपि बुद्ध्या कल्पान्तकालपवनोद्धतनक्रचक्रं को वा तरितुमुलधिं निधिं भुजाभ्यां सोऽहं तथापि तव भक्तिवशान्मुनीश कस्तुस्तं विगतशक्तिरपि प्रवृत्ताः प्रीत्यार्थवीर्यं विचारमृगिं मृगेन्द्रं नाभेतिकी निजशीशोपलिपालनार्थम् अल्पं श्रुतं श्रुतवता परिहासधामं तभक्तिरेवं मुखेरीकुरेतु वलान्मां यत्कोकिलकीलमधो मधुरं विरोति तच्चारुच्यूतकलिकानिकरेकहेतुः तत्संसेन भवसन्ततिसन्निबद्धं पापं क्षणाक्षयमुपेतु शरीरभाजाम् आक्रान्तलोकमलिनीलशेषमाशु सूर्याशिभिनव शार्वरमन्धकारं मत्वेति नाथ तव संसेन मयेद मारभ्यते तनुधियापि तव प्रभावात् चेतो हरिषति सन्तानलीनीदलेषु मुक्ता फलद्युतिमुपेतु ननुन्दबिन्दुः आस्तास्तव नमस्तसमस्तदोषं तस्कता हि जगता दुरितानि हन्ते दूरे सहस्रकिरणाकिरतौ प्रभेव पद्माकरेषु जलजानि विकासभाजिं नातन्दभूतभुवनभूषणभूतनाथ भूतेर्गुणैर्भवी भवन्तं भीष्टुवन्ताः तुल्या भवन्ति भवतो ननु तेन किं वा भूत्याश्रितम् इहं नास्ति समं करोति। दृष्टा वा भवन्तमनिवेशविलोकनीयं नान्यत्र तोषमुपयाति जनस्य चक्षुः। पीत्वा पयशशिखरद्यूतदुग्धसिन्धो क्षारं जलं जलनिधेरसितकम् इच्छेत। येषान्तरागरुचिभिः परमाणुभिस्तं निर्मात् प्रीतस्त्रिभुवनैकललामभूत। तावन्तेव खलु नप्यन्याव पृथिव्यां यत्ते समानं परं न हि रूपमस्ति। वक्रत्ते सुरनरोरगनेत्रहारी निःशेषनिर्जितजगत्त्रये उपयोपमानं बिम्बं कलङ्कमलिनीकनिशाकरस्य यद्वासरे भवति पाण्डुपलाशकल्पं। सम्पूर्णमण्डलशशाङ्कलाकलाप शुभ्रागुणा श्रीभुवनं तव लङ्घयन्ति। ते संश्रिता श्रीजगदीश्वरनाथमेकं कस्ता निवारयति सञ्चरतो यथेष्टम्। चित्रं किमत्र यदि ते त्रिदशाङ्गनाभिः नित्यं मनागपि मनो न विकारमार्गं। कल्पान्तकालमरुताचलिताञ्चलेनं किमन्द्राद्रिशिखरं चलितं कदाचित्। निर्गुं वर्जितपवर्जिततैलपूराः कृत्स्नं जगत्रमिदं प्रकटीकरोषि। गम्यो न जातु मरुताचलिताञ्चलानां दीपोपरस्तमसि नाथ जगत्प्रकाशाः। नास्तं कदाचिदुपयासि न राहुगम्या स्पष्टीकरोषि सहसा युक्पजगन्ति। लम्बोधरोधरनिरुद्धमहाप्रभावा सूर्यातिशाहि महिमासि मुनीन्द्रलोकेः। नित्योदयं दलितमोहमहान्धकारं गम्यं न वदनस्य न वारिदानानां। विभ्राजते तौ मुखाब्जमनल्पकान्तिं विद्योत जगत्पूर्वशशाङ्कबिम्बं। कीशर्वरीषु शशिना हि विवस्तत्वा युष्मिन्मुखेन्दलिष्टेषु तमस्सु नाथं। निष्पन्शालिनी वलिनी शालिनी जीवलोके कार्ये क्रियर्जलधरेर्जलभारनम्रे। ज्ञानं यथा तव विभाति कृतावकाशं नैवं तथा हरिहरादिषु नायकेषु। तेजं स्फुरन्मनीषु याति यथा महत्त्वं नैवं तु काच शकले किरणाकुलेपम्। मन्ये वरं हरिहरादेव दृष्टा दृष्टेष्वेषु हृदयातो यतोषमेति। कीवीक्षितेन भवता भुवेन नान्या कस्मिन् मनोहरति नाथ भवान्तरेऽपि। स्त्रीणा शतानि षट्सि जनयन्ति पुत्रान् नान्या सुतं तद्रूपं जननी प्रसूता। सर्वादिशो ददति भानि सहस्ररश्मिं प्राचैव दिगन्नयन्ति स्फुरन्दुषु जालां। तामामनन्ति मुनः परं पुमास मादित्यवर्णं तमस्पुरस्तात्। तामेव समुगप्लभ्यं जयन्ति मृत्युं नान्या शिवं शिवपदस्य मुनीन्द्रपन्थाः। तामव्यं विभुं चिन्तं सङ्ख्यं माद्यं ब्रह्मामीश्वरमनन्तं मनङ्गकेन्तुं। योगीश्वरविदितयोगमनेकमेकं ज्ञानं स्वरूपं मलं प्रवदन्ति सन्ता। बुद्ध्यास्तमेव विदार्चितबुद्धिबोधात् त शङ्करोऽसि भुवनत्रय शङ्करत्वात्। धातासि धीरशिवमार्गविधेर्विधानाद् वक्तत्वमेव भगवान् पुरुषोत्तमासि। तुभ्यं नमः श्रीभुवनत्रिहराय नाथ तुभ्यं नमाक्षीतितलामलभूषणाय। तुभ्यं नमः श्रीजगतः परमेश्वराय तुभ्यं नमो जीनबोधिशोषणाय। को विस्मयोऽत्र यदि नाम गुणैरशेषे स्तसंश्रितावनिरवकाशतया मुनीश। दोषैरुपात विविधाश्रयजात गर्वे स्वप्नान्तरेऽपि न कदाचिदपि क्षितोऽसि। उच्चैरशोकतरुसंश्रितमुखयूक मा भातिरूपमलं भवतो नितान्तम्। स्पष्टोलसत्कीर्णमस्ततमो वितानं बिम्बं रवेरीव पयोधर पार्श्ववर्ती। सिंहासने मणिमयूखशिखा विचित्रे विभ्राजते तव वपुकनकावदातम्। बिम्बं विदुर्शुण्डुलतावितानं तुम्बं गोदाद्रिशिरशिवसहस्ररश्मे कुन्दावदातचलचामरचारुशोभं विभ्राजते तौ अपुकलधौतकान्तम् उच्चशाङ्कशुचनिर्जरवारिधारम् मुच्चेष्टं सुरगिरेरिव शान्तकोम्बम् छत्रत्रयं तव विभाति शशाङ्ककान्तम् मुच्चे स्थितं स्थगितभानुकरप्रतापम् मुक्ताफलप्रकरजालविवृद्धशोभम् प्रख्यापयत्रिजगता परमेश्वरन्तम् गम्भीरताररवपूरिद्विभाग स्त्रैलोक्यलोकशुभसङ्गमभूतिदक्षाः स्वधर्मराज्ये घोषणघोषकहासनाः के द्वन्द्विनर्तिते यशसा प्रवादी मन्दारसुन्दरमेरुसुपारिजात सन्तानकादिकुस्मोत्करवृष्टिरुद्रा गन्धोदबिन्दुशुभमन्दमरुत्प्रपाता दिव्यादिव पतति ते वचसा त्वातिवार्या शुभ्यत्प्रभावलय भूरि विभोते लोकत्रया द्युतिमत्ता द्युतिमक्षपन्तिम् पोदद्दिवाकर्निरन्तरभूरि संख्या दीप्त्या जयत्पपि निशामपि सौम्य सौम्यां स्वर्गापवर्गमार्गविमार्गनिष्ठाः सद्धर्मतत्त्वकथनैकपटुस्त्रिलोक्याः दिव्यध्वनार्तिते विशदार्थ सर्वा भाषा स्वभाव परिणाम गुणप्रयोज्या उन्निद्रहेम नवपङ्कजपुञ्जकान्तिं पर्यूकसन्नुकमयूकशिखाभिरामो पादोपदानि तव यत्र जिनेन्द्र दत्तो पद्मानि तत्र विबुधा परिकल्पयन्तीम् इस्तं यथा तव विभूतिर्भुजिनेन्द्रं धर्मोपदेशविधो न तथा परस्य यादृक्प्रभाद्रिङ्कृन्ता प्रहन्तन्धकारा यादृक्तो ग्रहग्रहनाशविकासनोऽपिम् शोतन्मदावीलविलोलकपोलमूलं मत्तभ्रमरभ्रमरनादविवृद्धकोपम् ऐरावताभमिमब्दुन्मापतन्तं दृष्टा वा भवं भवदिनो भवदाश्रितानां भिन्नेव कुम्भगलदुज्ज्वलशोणिताक्तं मुक्ताफलप्रकरभूषितभूमिभागा बद्धक्रमक्रमगतहरणाधिपोपे नाक्रामति क्रमयोगाचलसंश्रिता ते कल्पान्तकालपौनोद्वहिनकल्पं दावानलञ्ज्वलितमुज्ज्वलमूपलिङ्गं विश्वं जगत्सुमीवं सम्मुखमापतन्तं तन्नाम कीर्तञ्जलं समस्तशेषं रक्तेक्षणसमदकोकिलकण्ठनीलं क्रोधोनतो फणिन्मुफन्मापतन्तं आक्रामति क्रमयोगेन नीरस्तशङ्कं स्तन्नाम नागदमनीरदयस्य पुस्या वल्गत्तुरङ्गजगर्जित भीमनाद बाजो बलं वलवतामपति भूपतिनामम् उद्यद्दिवाकर्मयुक्खशिखापवित्तं त्वकीर्तनातमीवाशुभिदामुपेतिं कुन्ताग्रभिनगशोणितवारिवाह वेगावतारतरनातुरयोध भीमे युद्धे जय विजित दुर्जय जय पक्षा स्त्वत्पादपङ्कजसवनाश्रयिणो लभन्ते अम्भो निदोक्षोदितभीषणक्रचक्रं पाठीनपीठभयदोलम्भनवाडवाग्नो रङ्गतरङ्गशिखरस्थितयानपात्रा स्त्रासं विहाय भवता स्मरणाद्व्रजन्तीम् उद्भूतभीषञ्जलोदरभारभुग्ना शोचादशामुपकताच्युतजीविताशा तत्पादपङ्करजोऽमृतदिग्धदेहा मर्त्या भवन्ति मकरध्वजतुल्यरूपा आपादकण्ठमुरशृङ्खलवेष्टिताङ्गं गाढं बृहन्निगडकोटिनिघृष्टजङ्गा तन्नाममन्तमनिशामनुजा स्मरन्ताः सद्यं स्वयं विगतबन्धभया भवन्तीम् मत्तद्रुपेन्द्रमृगराजदवानलाही सङ्ग्रामवारिधि महोदरबन्धनोस्तं तस्याशिनाशमुपयाति भवं भिवेयं यत्त्वावकं स्तवमीमं मतिमानधीते स्तोत्रं तजं तव जिनेन्द्रगुणैर्निबन्धा भक्त्या मया रुचिरवर्णविचित्रपुष्पां दत्ते जनोह कण्ठगतां रजस्यां। भक्तमानतुङ्गवश्या समीपत्य लक्ष्मीम्। इति भक्ताम्बरस्तोत्र सम्पूर्णम्। श्री आदिनाथार्पणमस्तु।